नमस्ते वार्ता संस्कृतं प्रति स्वागतम्। इयमत्र अश्वती अंबिका विजयन्। आदौ प्रमुखाः वार्ताः। പ്രദേശങ്ങളിലായിട്ട് തന്നെ കാടിനകത്തായിട്ട് സാന്നിധ്യങ്ങൾ നമ്മൾ കണ്ടിട്ടുണ്ട്. ഇന്ന് ക്യാമറ ട്രാപ്പ് ഇമേജസ് ഇപ്പോൾ ചെക്ക് ചെയ്ത് കഴിഞ്ഞിട്ടുണ്ട്, അനലൈസ് ചെയ്തുകൊണ്ടിരിക്കുകയാണ്. അപ്പോൾ അതിൽ ഇമേജസ് എല്ലാം आपद्घरः व्याघ्रः पञ्जरकोल्ली स्थाने एव व्याघ्रसान्निध्यं ज्ञात्वा वनं विभागः डॉक्टर अरुण स्खरिया स्थानं प्राप्स्यति। दौत्यविलम्बतायां प्रतिषेधमुखे सन्ति तद्देशस्थाः। മാത്രം ഒരു സെർച്ചിങ്ങിന് പോകും. മറ്റ് സ്ഥലങ്ങളിലുള്ള പോലെ നമ്മൾ ഒരു കംപ്ലീറ്റ് കോമ്പിംഗ് ഇന്ന് നടത്താൻ ഉദ്ദേശിക്കുന്നില്ല. എല്ലാ ആൾക്കാരും वयनाड चेकोडी स्थाने अपि व्याघ्रसान्निध्यम् अनुभवन्ति तद्देशस्थाः। वनप्रदेशात् भीत्याः परिसमाप्तिः नास्त्येव पालक्काड वाळयार स्थाने वनगजानाम् आक्रमः सन्ति। कार्षिकक्षेत्रे कार्यनिरतं युवकम् आक्रमितः वनगजः। पट्टाम्बिस्थाने अपि व्याघ्रं दृष्टमिति सूचना प्राप्ता। भीतिमुखे पत्तनापुरमपि। मुम्बै आतंकवाद घटनायां निर्णायक परिवर्तनं जातं। मुख्यसूत्रधारं तहावुर राणं भारताय ददाति। राष्ट्रात् प्रेषणम् अंगीकृत्य यूएस सर्वोच्चन्यायालयः राणा इत्यस्य याचिकापत्रं विषयेऽस्मिन् पर्यत्यक्तमस्ति। कैरळीतः जनत्रयाय राष्ट्रपतेः विशिष्टसेवा पुरस्काराः। एडीजीपी विजयनाय विशेषोपहारः। गणतन्त्रदिनघोषसज्जतायां भारतं। राष्ट्रपति अद्य राष्ट्रम् अभिसम्बोधयति। वार्ताः विस्तरेण। 21-द्विसहस्रतमकाले यदि डोनाल्ड ट्रम्पस्य पदनियुक्तिं भवेत् तर्हि यूक्रेन् युद्धं न भवति स्म इति रष्यन् राष्ट्रपति व्लाडिमिर् पुटिन् वदति स्म। यूक्रेन् विषये चर्चायै सिद्धः भवति इति च पुटिन् अवदत्। राजनैतिकतया तथा नैतन्त्रस्तरे च श्रद्धेयः प्रस्तावः भवति। पुटिन् पक्षात् आगतः प्रस्तावः। 21-द्विसहस्रतमवर्षे प्रवृत्ते निर्वाचने ट्रम्पः अधिकारे आसीत् तर्हि यूक्रेन् युद्धं प्रवृत्तं नासीत् इति पुटिन् उक्तवान्। यूक्रेन् युद्धस्य हेतुकं नाटो निर्देशं ट्रम्प काले तस्मिन्नेव बहिष्करोति स्म इत्यस्ति पुटिनस्य परोक्षप्रस्तावः। I'd like to say that Russia never refused to come into contact with the United States administration, and it is through no fault of ours that the previous administration refused to communicate. I always had business-like relations with the previous US president that were very business-like and pragmatic, but there was trust as well. Now, if he had been the president, if the victory wasn't stolen from him in 2020, maybe the Ukrainian crisis that arose in 2022 would have never appeared. 21-द्विसहस्रतमकाले जयप्रापणं ट्रम्पस्य पक्षात् मार्गवक्रं कारितमासीत्। अनेन कारणेनैव रष्या युद्धमागतमासीत्। यूक्रेन् नियन्त्रणे वर्तमान रष्या प्रविश्याद्वयस्य कार्ये अन्तिमनिर्णयम् अपेक्षितमस्ति। अस्मिन् कार्ये ट्रम्प युद्धं निवारयितुम् एव चिन्तयति स्म इति वारं वारं पुटिन् निदिशति स्म। बैडन् प्रशासनपक्षः यूक्रेनम् अनुकूलयति स्म। बैडन् पक्षेन साकं पुटिनस्य विरोधमेव अस्मिन् प्रस्तावे अपि दर्शयति। एवं राजनैतिकरङ्गे कोलाहलकरः प्रस्तावः भवति पुटिनस्य। राष्ट्रान्तरीयवार्तादलं जनम्। प्रधानमन्त्री नरेन्द्रमोदिना साकं मेलनं कृत्वा इण्डोनेशियन् राष्ट्रपतिः प्रबोवो सुबियान्तो दहलीस्थ हैदराबाद हाउस् मध्ये आसीत् द्वयोः राष्ट्रप्रवरयोः मेलनं। राष्ट्रपतिभवनम् आगत प्रबोवो वर्याय प्रातः आचारपरं स्वीकरणं दत्तमासीत्। प्रबोवो इत्यस्य प्रथम भारतसन्दर्शनमासीत् इदं। श्वस्तनगणतन्त्रदिनपर्यटने मुख्य अतिथिः भवति प्रबोवो। राष्ट्रपतिभवनं प्राप्त इण्डोनेशियन् राष्ट्रपतिं राष्ट्रपति द्रौपदी मुर्मु तथा प्रधानमन्त्री नरेन्द्रमोदी च मिलित्वा एव स्वागतीकृतौ।
गणतन्त्रदिनाचरणस्य भागतया राष्ट्रराजधानी सिद्धा भवति। परेड् निमित्तं सज्जताः अन्तिमस्तरे सन्ति। श्वः भविष्यमान आघोषकार्यक्रमे इण्डोनेशियन् राष्ट्रपतिः मुख्य अतिथिः भविष्यति। त्रीण्यधिक-द्विसहस्रतमकाले अक्टोबर् मासस्य 7 दिनाङ्के गृहीत 4 महिलाबन्दिजनान् अद्य हमास् मोचयति इति सूचना। अक्टोबर् मासस्य 7 दिनाङ्के गृहीत 4 महिलासैनिकानां कार्ये एव मुक्तिप्रस्तावः प्राप्तः। निरीक्षणदायित्वे वर्तमानः 6 वनिता सैनिकोद्योगस्थः 23-द्विसहस्रतमवर्षे अक्टोबर् 7 दिनाङ्के हमास् निबध्नात् एषु एकम् अवदत्। निबद्धासु लेरी आल्बर्ट्, डानियल्ला गिल्बो, करीना एरियेव्, नामा लेव्या इत्येताः सैनिकोद्योगस्थः विमुक्ताः भविष्यन्ति स्यात्। निबद्धासु एकां सैनिकोद्योगस्तां पूर्वम् इस्रायेल् प्रतिरोधसेना विमोचयत। शनिवासरेषु निबद्धानां विमोचनं करिष्यति इति इस्रायेलेन हमास् संविदाम् अकरोत्। संविदाकरणात् गतसप्ताहे 3 विमोचिताः अभवन्। आगामि शनिवासरे बन्दित्रयं विमोचयिष्यति। आद्यघट्टमोचनपद्धति प्रचलति। 42 दिनानि भवति आद्यघट्टम्। उभावभिघट्टे च इस्रायेले बन्दीनां पालस्तीनियन् युद्धबन्दीनां मोचनं च भविष्यति। अधिकारप्राप्तिपूर्वं बन्दीनां मोचनं साधयेत इति ट्रम्पस्य अन्त्यशासनं प्राबल्ये जातः एवं। राष्ट्रान्तरीयदलं जनम्। मुम्बै आतङ्कवादघटनायाः मुख्यसूत्रधारकं तहावुर् राणं भारताय ददाति। राष्ट्रात् प्रेषणं US सर्वोच्चन्यायालयम् अङ्गीकृतमस्ति। प्रस्तावं विरुध्य राणया समर्पितं याचिकापत्रसमर्पणं US सर्वोच्चन्यायालयेन परित्यक्तमासीत्। स्वीय अन्यदेशप्रेषणं निरोधनं करणीयम् इति आവശ്यम् उन्नीय तहावुर् राणा नवम्बर् मासे US अत्युच्चन्यायालये हर्जिपत्रिकां समर्पितवान् आसीत्। जनवरी मासस्य 21 दिनाङ्के हर्जिपत्रिकां तिरस्क्रियति इति अत्युच्चन्यायालयः। एकस्मिन् एव विषये द्विवारं विचारणा न भवत् इति भरणघटनायां विद्यमानम् अवकाशं संरक्षणीयम् इति आവശ്यम् उन्नीय आसीत् राणायाः सेरोशररी हर्जिपत्रिका समर्पणम्। राणां विरुद्ध विचारणां प्रवर्त्य न्यायालयम् आरभ्य फेडरल् न्यायालये अपि राणा नियमप्रक्रमान् करोत्। सर्वत्रापि राणा पराजयं प्राप्तवान् आसीत्। अन्तिममार्गम् इत्यनेन सम्प्राप्त अत्युच्चन्यायालयम् अपि राणाम् अत्यचत्। अधुना समीपकाले एव राणायाः परदेशः प्राप्तिः याथार्थ्यं भविष्यति। 19-द्विसहस्रतमे वर्षे डिसेम्बर् मासे आसीत् राणां भारताय प्राप्त्यम् इति भारतस्य आवश्यम् अमेरिका नयतन्त्रविभागाय सूचनादानकालाः। अस्य पश्चात् 20-द्विसहस्रतमे जून् मासे अस्य बन्धनं करणीयम् इति आवश्यम् उन्नीतम् आसीत्। सर्वविधनयतन्त्रप्रक्रमाणाम् अनुकूल अवस्थां स्वीकृत्य अमेरिका अत्युच्चन्यायालये समर्पित अन्तिमहर्जी अपि तिरस्कृते साहचर्ये बहिष्करणं समीपे एव भविष्यति। राणां भारतम् आनीय विचारणां कर्तुं तथा शिक्षां कर्तुम् अपि अतीव सुरक्षा संविधानं करणीयं भवति। विदेशकार्यमन्त्रालयम् आभ्यन्तरमन्त्रालयम् अपि अस्य अनुबन्धविभागाः अपि विषयेऽस्मिन् सिद्धता आरब्धा अस्ति इत्येव सूचना। भारतप्रवर्ता भीकराक्रमणस्य निगूढतां प्रति प्रकाशम् आनयति राणायाः भारत आनयनं। वार्तादलं जनम्। राष्ट्रराजधान्यां निर्वाचनप्रचारणम् अन्तिमस्तरं प्रति भाजपादलायै केन्द्रमन्त्री अमित शाह अद्य प्रचारणकार्याय अवतरिष्यति। रजौरी गार्डन मध्ये तथा त्रिनगर मध्ये च समायोजितकार्यक्रमे केन्द्रमन्त्री अमित शाह प्रभाषणं करिष्यति। आदर्शनगर स्थाने केन्द्रमन्त्रिणः रोड शो अपि भविष्यति। राष्ट्रस्य विविधमण्डले 70 स्थाने निर्वाचनं फेब्रुवरी मासस्य 5 दिनाङ्के भविष्यति। वार्ता संस्कृतम् अत्र सम्बध्यते। अग्रिमवार्ता संस्कृतं श्वः सायं 5:05 अधिकवार्तानां दृश्यानां कृते जनम् tv.com सन्दृश्यतां। शुभं भूयात्।